योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। निपात एकाचन तत्र दलकृत्यप्रदर्शनसन्दर्भे निपातशब्दस्य एकाच्छब्दस्य च दलकृत्यम् अस्माभिर्दृष्टं। ततः परम् एकाज्ग्रहणस्य दलकृत्यसन्दर्भे एव कश्चन विचारः आरब्धः। अच्ग्रहणेनैव इष्टसिद्धिर्भवति, एकग्रहणं पुनर्नापेक्षितम् इति रूपः। तदत्र इदानीं द्रष्टव्यम्। किमारभ्यते? यदि तत्पुरुषोऽयं समानाधिकरणः नार्थः एकग्रहणेन इत्यारम्भः। तत्पुरुषोऽयं कर्मधारयः इत्युक्तं। तर्हि कर्मधारयः इत्यनेन किं सिद्धम्? एकश्च असौ अच् च इति सिद्धम्। तर्हि एकश्च असौ अच् च इति करणसन्दर्भे यदेव अच् तदेव एकम् इति अर्थः वक्तव्यः। तर्हि यथा ज्येष्ठः पुत्रः, य एव ज्येष्ठः स एव पुत्रः इति न वदामः। ज्येष्ठः पुत्रः इति कथनसन्दर्भे इतरेपि पुत्राः सन्ति, तेषु अयं ज्येष्ठः इति वदामः। तथा न कुर्मः तत्र। अत्र तथा नास्ति। अत्र तु कर्मधारयः कृतः। य एव एकः स एव अच् इत्युक्तम्। तर्हि य एव एकः स एव अच् अपेक्षितश्चेत् एक इति मास्तु अच् इति वदतु, तावता इष्टसिद्धिर्भवति खलु। अज्रूपः यः निपातः इति व्याख्यानं कुर्मः। एकाजित् पश्यन्तु, एतेन किं लाघवम्? एकाजिति पदमस्ति चेदेव बहुव्रीहि समासो वा कर्मधारयो वा इति संशयः उद्भेति। यदि एकग्रहणं निष्कासयामः, निपात अजनान् इति सूत्रं कुर्मः, तदानीं बहुव्रीहिर्वा कर्मधारयो वा इति संशयोऽपि नास्ति। यतोहि समासः नास्ति खलु। समासः अस्ति चेत् कः इति संशयः। एकग्रहणम् अस्ति चेत् समासः भवति, एकग्रहणं नास्ति चेत् समासोऽपि नास्ति। तस्मात् संशयः अपि न भवति इति तस्य प्रश्नः। यदि तत्पुरुषोऽयं समानाधिकरणः नार्थः एकग्रहणेन इति वदति, तर्हि किं सिद्धम्? निपातः अच् अनाङ् इति सूत्रं। कः अर्थः? अज् यः निपातः सः प्ररिह्य संज्ञो भवति आङ्गं वर्जयित्वा इत्यर्थः। तर्हि आङ् भिन्नः यः निपातः अज् सः प्ररिह्य संज्ञको भवति इति। इह कस्मान्न भवति? यदि एकग्रहणं न क्रियते, प्रेदं ब्रह्म प्रेदं क्षत्रम् इत्यत्र कस्मान्न प्राप्नोति। किमर्थम् अयं प्रश्नः उदेति? अत्र भाष्यकाराणां पङ्क्तिषु अस्माभिः सम्यक् चिन्तनं कर्तव्यं। भोः, मया उच्यमानं कः अर्थः मया पूर्वमुक्तः? अज्रूपः यः निपातः इत्युक्तः। तच्च कथं लब्धम्? एकाजित्यत्र कर्मधारयसमासेन लब्धम्। इदानीम् एकग्रहणं यदा निष्कासितं तदानीं सूत्रं किं? निपात अजनाङ् इति सूत्रम्। तदानीं कः अर्थः लभ्यते इति पूर्वपक्षी चिन्तयति इत्युक्ते, अच् इति निपातस्य विशेषणम्। अच् इति निपातस्य विशेषणम्। विशेषणं चेत् किं भवति? तदन्तविधिर्भवति। येन विधिस्तदन्तस्य। तर्हि कः अर्थः लभ्यते? अजन्तस्य निपातस्य प्ररिह्य संज्ञा भवति इत्यर्थः लभ्यते। कः अर्थः लभ्यते? अजन्तः यः निपातः तस्य प्ररिह्य संज्ञा भवति इत्यर्थः लभ्यते। कदा? निपातं प्रति अच् इति विशेषणम् इति स्वीकुर्मश्चेत्, तदानीम् अजन्तः निपातः इति यदा उच्यते तदानीं प्र इत्यपि अजन्तः निपातः। प्र इत्यत्र अन्ते वर्तते अच्। तर्हि अच् अन्ते यस्य सः अजन्तः निपातः अयं। तर्हि पुनस्तः स एव दोषः प्रेदं ब्रह्मा प्रेदं क्षत्रम् इत्यत्र प्राप्नोति। कथमत्र न प्राप्नोति इति प्रश्ने अजेवयो निपातः इत्येवं विज्ञायते। एवं वक्तुं शक्यते खलु। अजेवयो निपातः भवता किमुच्यते? अच्चित्यस्य कृते निपात इति विशेष्यम्, निपातस्य अजिति विशेषणम्। अतः किं भवति? अजन्तम् इति भवति इति भवान् वदन्नस्ति। परन्तु अहं कथं व्याख्यानं करोमि? अच् इति निपातस्य विशेषणं न इति व्याख्यानं करोमि। तर्हि अच् निपातयोर्मध्ये विशेषणविशेषणभावो नास्ति। तर्हि कः अर्थः स्वीक्रियते? समानाधिकरण्येन व्यपदेशः क्रियते अच् यः निपातः इति। अच् निपातस्य विशेषणं न, अज् अपि निपातः, अजेव यः निपातः इति। तर्हि समानाधिकरण्येन व्यपदेशः।
अच् इति विशेष्यम् अतः किं जातं तदन्तविधिर्नास्ति तदन्तविधिर्नास्ति चेत् अच् यः निपातः इति वदामः अत्र प्र इति अच् यः निपातः इति वक्तुं न शक्यते प्र इति अजन्तः निपातः उ इ इति तावत् अच् यः निपातः इ इन्द्रः उ उमेशः इत्यत्र इ उ एतत् सर्वम् अच् यः निपातः परन्तु प्र इत्यत्र अजन्तः निपातः तस्मात् क्लेशो नास्ति इति भाष्यकारेण समाधानं दत्तम् सत्यं वा यदि तत्पुरुषोऽयं सामानाधिकरणः नार्थः एकग्रहणेन एकग्रहणं मास्तु भोः इति प्रश्नकारिणः प्रश्नः प्रश्नकर्ता एतं प्रश्नं पृच्छति प्रश्ने पृष्टे भाष्यकारः तं प्रति पृच्छति पुनः यदि भोः भवता एकग्रहणं न क्रियते तर्हि प्रेदं ब्रह्म प्रेदं क्षत्रमित्यत्र दोषः खलु इति भाष्यकारः कं पृच्छति यः प्रश्नं पृच्छति तं प्रति अयं प्रश्नः तदानीं प्रश्नकर्ता किं करोति अजेवयः निपातः इति व्याख्यानं करोमि तेन इष्टसिद्धिर्भवति इति प्रश्नकर्ता वदति प्रश्नकर्ता अतः किं लिखितं तत्र समाधानभाष्यमिति न लिखितं प्रत्याक्षेपबाधकभाष्यमिति लिखितम् आक्षेपभाष्यम् आक्षेपकर्तुः प्रत्याक्षेपभाष्यं भाष्यकारस्य ततः परं प्रत्याक्षेपस्य खण्डनभाष्यं तर्हि भाष्यकारस्य पंक्तिं खण्डयन् अस्ति अजेवयः निपातः इति रूपेण एवं प्रश्ने प्राप्ते भाष्यकारः पुनः वदति किं वक्तव्यमेतत् किं वक्तव्यमेतत् इत्यस्य कः अर्थः अत्र पश्यन्तु अत्र लिखितमस्ति किं वक्तव्यमेतत् निपातस्य न्यायप्राप्तविशेष्यत्वाभावः यः सः वक्तव्यो वा वक्तव्यं खलु एतत् अर्थात् अच्युति वर्णग्रहणं निपात इति समुदायः वर्णग्रहणं सर्वदा समुदायस्य विशेषणं भवति तस्मात् विशेषणं भवति इत्यतः अजन्तः इति वास्तविकरीत्या अर्थः लभ्यते व्याकरणशास्त्रे येन विधिस्तदन्तस्य इति सूत्रमस्ति इति कृत्वा अजन्तः इत्यर्थः लभ्यते वास्तविकरीत्या परन्तु सः अर्थः इदानीं भवता न स्वीक्रियमाणः अजन्त इति न वदति भवान् अज्रूपः यः निपातः विदति तर्हि अजन्तः यः निपातः इति अर्थं त्यक्त्वा अज्रूपः इति यः अर्थः स्वीक्रियमाणः तत्र कोऽपि विशेषः भवता वक्तव्यः भवति वा एतदर्थं किमपि यत्नः कर्तव्यः भवति वा इति पृष्टे नहि नहि इत्युक्ते न वक्तव्यं नहि कथमनुच्यमानं गम्यते यदि भवान् न वदति तर्हि कथम् अवगम्यते अज्रूपः इति कथं ज्ञायते अजन्त इत्येव ज्ञायेत अज्रूपः इति ज्ञानं न भवितुमर्हति कथं ज्ञायते कथमनुच्यमानं गम्यते अज्ग्रहणसामर्थ्यात् इति वदति अच् ग्रहणसामर्थ्यात् कथं यदि हि अच्चान्यच्च तत्र स्यात् अज्ग्रहणम् अनर्थकं स्यात् भोः यत्र अजपि भवति अन्यः अपि भवति तत्र अच्युति ग्रहणस्य किमपि प्रयोजनमेव नास्ति सत्यं खलु मया एवं कर्तव्यमस्ति 10 जनाः कक्षायां सन्ति तत्र बालिकाः अद्य क्रीडां न क्रीडेयुः इति वदन् अस्मि अहं तत्र बालिकाः न क्रीडेयुः इति कथनानन्तरमपि सर्वे क्रीडार्थं गच्छन्ति चेत् बालिकाः इति कथनस्य किं प्रयोजनं प्रयोजनं नास्ति तद्वदत्रापि अच् ग्रहणं कृत्वापि अच् हल् सर्वत्रापि एतत् सूत्रं यदि प्रवर्तते तर्हि अच् ग्रहणस्य किं प्रयोजनं किमपि प्रयोजनं नास्ति अतः अयमर्थः सिद्धः भवति कः अज् यः निपातः इत्यस्य अज् रूपः निपातः इति तस्मात् अनुच्यमानमपि गम्यते इति वदन् अस्ति सः अज्ग्रहणसामर्थ्यात् यदि हि अच्चान्यच्च तत्र स्यात् अज्ग्रहणमनर्थकं स्यात् इदानीं पुनः प्रश्नः भोः भवान् यद् वदति अज्ग्रहणस्य यदि अन्यत् किमपि प्रयोजनमेव नास्ति तर्हि अज्ग्रहणस्य इदं प्रयोजनमिति वक्तुं शक्नुमः सत्यं खलु कश्चित् अत्र आगतः सः आगतः तस्मै किमपि कार्यं दातव्यमेव सः अन्यत् कार्यं कर्तुं नैव शक्नोति इत्युक्ते यः शक्नोति तत्तु दातव्यं
इति खलु। तर्हि यदि सः कार्यत्रयं चतुष्टयं कर्तुं सामर्थ्यवान् तदानीम् इदमेव कार्यं दातव्यमिति कोऽपि नियमः नास्ति। सत्यं वा? यदि आगन्ता एकमेव कार्यं कर्तुं शक्नोति तर्हि तस्मै तदेव दातव्यं। यदि सः सर्वं कर्तुं जानाति तर्हि तदेव इति नियमः नास्ति। तद्वदत्रापि यदि अच्ग्रहणस्य किमपि अन्यत् प्रयोजनमेव न स्यात् तर्हि एतत् प्रयोजनं भवता वक्तुं शक्यते। परन्तु अच्ग्रहणस्य प्रयोजनमस्ति। किं प्रयोजनम् अस्ति ह्यन्यदज्ग्रहणस्य प्रयोजनं किम् अजन्तस्य यथा स्यात् फलं तस्य मा भूत्। सत्यं खलु? अच्ग्रहणस्य प्रयोजनमस्ति। यथा पश्यन्तु प्रपरा अप प्रपरा अपसम् अनु अव सम् इति वर्तते। सम् इति कीदृशः अयम्? एकः एव अच् अस्ति सम् इत्यत्र, परन्तु हलन्तः अयम्। सत्यं वा? सम् हलन्तः, दुस् दुर् निस् निर् एते सर्वे हलन्ताः। एतेषां प्ररिह्यसंज्ञा न भवेदित्येतदर्थम् अत्र अज्ग्रहणं क्रियते। अजन्तानां निपातानां प्ररिह्यसंज्ञा भवति, हलन्तानां न भवति इति वक्तुम् अच्ग्रहणं चरितार्थम्। तस्मात् सति चारितार्थे अच्ग्रहणस्य अज्रूपः यः निपातः इति अर्थं कथयितुं सामर्थ्यं न भवति इति पृष्टे नैव दोषो न प्रयोजनम् इति वदति भाष्यकारः। अच्ग्रहणस्य सामर्थ्यमस्ति इदानीमपि। कथं भोः? मया उक्तं खलु हलन्तानां व्यावृत्तिः यथा स्यात् अजन्तानामेव प्रगृह्यसंज्ञा स्यात् तदर्थम् अच्ग्रहणं चरितार्थम्। अतः अज्रूपः यः निपातः इति अर्थः वक्तुं न शक्यते इति उक्तं खलु इति चेत् भाष्यकारः किं वक्तुम् इच्छति इत्युक्ते भो हलन्तानां कृते भवान् प्रगृह्यसंज्ञां करोतु, कः क्लेशः? प्रगृह्यसंज्ञायाः कार्यं किम्? अणो प्रगृह्यस्यानुनासिकः इति अनुनासिकनिषेधः। कृतः प्रगृह्यासि नित्यमिति प्रकृतिभावः। हलन्तानां कृते प्रगृह्यसंज्ञा क्रियते चेत् प्रकृतिभावः अपि साधनीयः नास्ति, अनुनासिकनिषेधः अपि साधनीयः नास्ति। तर्हि तस्य प्रगृह्यसंज्ञां कृत्वा भवान् किं करोति? प्रयोजनमपि नास्ति, दोषः अपि नास्ति। अतः अच्ग्रहणेन अजन्तानां प्रगृह्यसंज्ञा भवेत्, हलन्तानां न भवेत् इत्येतदर्थम् अच्ग्रहणम् इति वक्तुं न शक्यते। यतोहि तथा अच्ग्रहणं कृत्वा किमपि साधनीयमेव नास्ति। अच्ग्रहणं करोतु न वा करोतु, हलन्तस्य प्रगृह्यसंज्ञा भवतु न वा भवतु, किमपि प्रयोजनं नास्ति। हलन्तानां प्रगृह्यसंज्ञा अस्ति चेत् किं प्रकृतिभावः भवति वा? न भवति। नास्ति चेत् सन्धिर्भवति वा? तदपि न भवति। तस्मात् नैव दोषो न प्रयोजनम्। अतः हलन्तानां प्रगृह्यसंज्ञायां प्रयोजनाभावादेव हलन्तेषु प्रगृह्यसंज्ञा न भवति। तर्हि कुत्र भवति प्रगृह्यसंज्ञा? अजन्तेषु एव भवति। तर्हि अजन्तेषु एव यदि प्रकृतिभावः अर्थात् प्रगृह्यसंज्ञा, तर्हि अज्ग्रहणं किमर्थं कर्तव्यं? न क्रियते चेदपि अजन्तेष्वेव खलु भवति। क्रियते चेदपि अजन्तेष्वेव, न क्रियते चेदपि अजन्तेष्वेव इत्युक्ते कृतं व्यर्थम्। सत्यं खलु? सः इदानीं कश्चन गृहे अतिथिरागतः, सः यदि रोटिकामेव खादति, अन्नादिकं न खादति, तर्हि मम गृहे केवलम् अन्नं कृतमस्ति परन्तु सः न खादति इति कृत्वा मया किं कर्तव्यं? रोटिका निर्मातव्या। सः अन्नमेव खादितुम् इच्छति चेत् पुनः मया किमर्थं रोटिका निर्मातव्या? तद्वत् जातम् इदानीं। यदि प्रगृह्यसंज्ञा कृते अच्ग्रहणे अकृते अच्ग्रहणे कथञ्चिदपि अजन्तस्य एव भवति तर्हि अच्ग्रहणं किमर्थं कर्तव्यं? न कर्तव्यं। तत् कृतं किं ज्ञापयति? अज्रूपः यः निपातः इत्यर्थं ज्ञापयति इति लिखितम्। अतः नैव दोषो न प्रयोजनम्। एवमपि कुत एतत् द्वयोः परिभाषयोः सावकाशयोः समवस्थितयोः आद्यन्तवदेकस्मिन् येन विधिस्तदन्तस्य इति च इयमिह परिभाषा भविष्यति आद्यन्तवदेकस्मिन् इति इयञ्च न भविष्यति येन विधिस्तदन्तस्य इति मध्ये किञ्चित् सामर्थ्यानुपपत्तिप्रतिपादकं भाष्यम् आरब्धम्। किम् आरभ्यते?
अत्र किं वक्तुम् इच्छति भाष्यकारः इत्युक्ते भो इदानीं भवता परिभाषाद्वयं स्वीकृत्य अट्यमानमस्ति। निपात एका जनाङ् इत्यत्र एकग्रहणं त्यक्त्वा अच्युति विशेषणं भवति न भवति इति किञ्चित् मनसि भ्रमः अस्ति। इदानीम् अच्युति विशेषणं भवति न भवति इति वक्तुं किं कारणं? येन विधिस्तदं तस्याति तदन्तविधिः भवति वा न भवति वा इति प्रश्नः अस्ति। एवमेव अज्योनिपातः इति कथनसन्दर्भे व्यपदे आद्यन्तवदेकस्मिन् इत्युक्ते व्यपदेशिपदेकस्मिन् इति स्वीकर्तव्यं वा न वा इति सन्देहः अस्ति। इति परिभाषा द्वयमस्ति। अत्र द्वयोर्मध्ये किं स्वीकरणीयम् इत्युक्ते एकः वदति आद्यन्तवदेकस्मिन्, एकः वदति येन विधिस्तदन्तस्य। सत्यं खलु? पूर्वमुच्यमानमासीत् अजन्तनिपातः इति, तर्हि येन विधिस्तदन्तस्य तत्र अज्रूपः यः निपातः व्यपदेशिवदेकस्मिन्, तर्हि उभयोर्मध्ये किं स्वीकरणीयं, कथं नियमः क्रियते इति प्रश्नः। एवम् अपि कुत एतत् द्वयोः परिभाषयोः सावकाशयोः समवस्थितयोः आद्यन्तवदेकस्मिन् येन विधिस्तदन्तस्य इति च इयमिह परिभाषा भविष्यति आद्यन्तवदेकस्मिन् इति इयञ्च न भविष्यति येन विधिस्तदन्तस्य इति च द्वयोर्मध्ये इदं भवति इदं न भवति इति कथं भवता निर्णीयते भोः इति प्रश्ने अत्र सम्यक् निरूपणं करोति। समाप्यमानं भाष्यम्। आचार्यप्रवृत्तिर्ज्ञापयति। आचार्यप्रवृत्तिः इत्युक्ते आचार्याणां व्यवहारः। आचार्याः के? इतः प्राक्तनाः। भाष्यकारः आचार्यप्रवृत्तिः इति वदति इत्युक्ते प्राक्तनः पाणिनिः भवितुमर्हति अथवा वार्तिककारः। तर्हि आचार्यप्रवृत्तिर्ज्ञापयति। किं ज्ञापयति? यमिह परिभाषा भविष्यति का? आद्यन्तवदेकस्मिन् इति। आद्यन्तवदेकस्मिन् इत्येव परिभाषा अत्र प्रवर्तते। येन विधिस्तदन्तस्य इति न भवति। कुतः न भवति? यन्न भविष्यति येन विधिस्तदन्तस्य इति कथं ज्ञायते यदयम् अनाङ् इति प्रतिषेधं शास्ति इति वर्तते। अस्य भाष्यस्य कः आशयः? सम्यक् पश्यन्तु, सम्यक् दृश्यते चेत् अवगम्यते। अनाङ् इत्यत्र नकारलोपानन्तरं किम् अवशिष्यते? आ इति अवशिष्यते। आ इति अयम् अजन्तः वा अज्रूपः वा? अज्रूपः। अजन्तः भवेत् इत्युक्ते इतोपि केचन वर्णाः तत्र भवेयुः, परन्तु आ इति केवल अज्रूपः, अजन्तः नास्ति। अज्रूपः इत्यर्थः भवति चेदेव, यदि निपात एका जनाङ् इति सूत्रेण अजन्तस्य प्रगृह्य संज्ञा विधीयते, तर्हि आ इत्यस्य अजन्तत्वं नास्ति इत्यतः एव तत्र प्रगृह्य संज्ञा न प्राप्नोति। ज्ञायमानमस्ति वा? निपात एका जनाङ् इति सूत्रेण यदि अजन्तस्य प्रगृह्य संज्ञा विधीयते, तर्हि आ इति अयम् अजन्तः नास्ति। तर्हि अजन्तः नास्ति इति कृत्वा अस्य प्रगृह्य संज्ञा नैव प्राप्नोति। यदि न प्राप्यते तर्हि अनाङ् इति प्रतिषेधः न कर्तव्यः। परन्तु कृतः अनाङ् इति निषेधः कृतः, तेन किमवगम्यते? अत्र किमस्ति? येन विधिस्तदन्तस्य इति न प्रवर्तते, किन्तु आद्यन्तपदेकस्मिन् इति प्रवर्तते। तर्हि कः अर्थः सूत्रस्य? अज्रूपः यः निपातः सः प्रगृह्यसंज्ञः भवति इति। अज्रूपः यः निपातः इति यदा स्वीकुर्मः तदानीम् आ इति अज्रूपः निपातः, तर्हि तस्यापि प्रगृह्यसंज्ञा प्राप्नोति। तत् नेष्टम्, अतः सूत्रे अनाङ्ग्रहणं चरितार्थं भवति। तर्हि अयमर्थः अत्र स्मरणीयः। निपात एका जनाङ् इति सूत्रे अनाङ् इति यद् निषेधं करोति सूत्रकारः सः ज्ञापयति। अत्र अनाङ् अत्र किम्? एकाज्निपातः इति कथनसन्दर्भे अज्रूपः निपातः इत्यर्थः अपेक्षितः इति। तर्हि इदानीं प्रश्नः पुनः तदवस्थः। अज्रूपः निपातः इति अपेक्षितं चेत् एकग्रहणं नैव अपेक्षितं, तस्य किमपि प्रयोजनं नास्ति इत्येव सिद्धम्। एकग्रहणं व्यर्थमेव, तस्य प्रयोजनं नास्ति। तस्य प्रयोजनं नास्ति चेत् तद् निष्कासनीयं वा इति चेत् निष्कासनीयं वा न वा इति अग्रिमभाष्यं वदति। पश्यन्तु, आचार्यप्रवृत्तिर्ज्ञापयति। का आचार्यप्रवृत्तिः इत्युक्ते अन्तिमा पङ्क्तिः, अनाङ् इति प्रतिषेधशासनम्
यदयम् अनाङ् इति प्रतिषेधं चास्ति तादृश आचार्यप्रवृत्तिर्ज्ञापयति किं ज्ञापयति यमिह परिभाषा भवति आद्यन्तवदेकस्मिन् इति यन्न भविष्यति येन विधिस्तदन्तस्य इति। अतः अनाङ् इति ज्ञापकात् अत्र कः अर्थः स्वीक्रियते अज्रूपः यः निपातः सः प्ररिह्य सम्यको भवति इत्यर्थः स्वीक्रियते। यदि एवमर्थः स्वीक्रियते एकग्रहणं व्यर्थमेव तर्हि एवं तर्हि सिद्धे यद् अज्ग्रहणे क्रियमाणे एवं तर्हि सिद्धे सति यद् अज्ग्रहणे क्रियमाणे एकग्रहणं करोति सत्यं खलु अज्ग्रहणेन इष्टे सिद्धे पुनः एक इति ग्रहणं यत् करोति सूत्रकारः तद् व्यर्थं भवति तद् व्यर्थं सत् किं ज्ञापयति सर्वदा पाणिनीयसूत्रेषु किमपि एकं दलम् अथवा सूत्राणि व्यर्थानि भवन्ति चेत् तानि कमपि विशेषविषयं ज्ञापयन्ति तद् तत्र इदमिदानीं किमपि ज्ञापयति किं ज्ञापयति भोः इति प्रश्ने एकग्रहणं करोति तज्ज्ञापयत्याचार्यः किं ज्ञापयति अन्यत्र वर्णग्रहणे जातिग्रहणं भवति इति। तर्हि यत्र कुत्रचित् वर्णः गृह्यते चेत् तत्र वर्णजातिर्ग्रहणीया न तु एकः वर्णः इति विषयः अत्र एकग्रहणेन ज्ञाप्यते इति उच्यमानं। सम्यक् ज्ञायताम् अन्यत्र वर्णग्रहणे अन्यत्र नाम निपात एकाजनाङ् इति सूत्रं वर्जयित्वा अन्येषु सूत्रेषु कुत्रचित् अच् हल् इत्यादिकमुक्तमस्ति चेत् तत्र अच् इत्युक्ते अच्त्वावान् इत्यर्थः एकः इति नार्थः एकः अच् इति नार्थः बहूनि तत्र भवितुमर्हन्ति एवमेव हल् इत्युक्ते एकः हल् इति नार्थः बहु हल् तत्र भवितुमर्हति। जातिग्रहणं जातिग्रहणम् इत्युक्ते हल्त्वजातिवतां ग्रहणम् अच्त्वजातिवतां ग्रहणम् अच्त्वजातिः एकस्मिन्नेव अचि भवति द्वितीये अचि न भवति इति वक्तुं न शक्यते सर्वेषां तत्र ग्रहणं भवति। यथा तदत्र उदाहरणसहितं निरूपणं करोति यदेकग्रहणं करोति तज्ज्ञापयत्याचार्यः अन्यत्र वर्णग्रहणे जातिग्रहणं भवति इति किमेतस्य ज्ञापने प्रयोजनम् भोः भवान् ज्ञापितवान् ज्ञापनस्य किमपि प्रयोजनमपेक्षितं खलु एवं कोऽपि अंशः ज्ञाप्यते चेत् एषा एका परिभाषा वर्णग्रहणे जातिग्रहणम् इति अस्याः परिभाषायाः स्वरूपं वर्णग्रहणे जातिग्रहणमिति एका परिभाषा एषा परिभाषा अत्रैव एकग्रहणेन ज्ञाप्यमाना किमेतस्य ज्ञापने प्रयोजनम् इति प्रश्नः। उत्तरं यच्छति दम्भेर्हल् ग्रहणस्य जातिवाचकत्वात् सिद्धम् इति। किमुदाहरणं धिप्सति इत्युदाहरणं धिप्सति इत्युदाहरणं कर्तव्यमस्ति। दम्भधातोः सन् प्रत्ययः सम्यक् ज्ञायतां सम्यक् अर्थात् प्रक्रियां पश्यन्तु। दम्भधातोः कः प्रत्ययः सन् प्रत्ययः तत्र दम्भधातोः अकारस्य इकारः भवति दिम्ब इति जातं दिम्भ इति जातं स्वीक्रियतां प्रक्रिया कदाचित् अग्रे अवगम्येत तर्हि किं जातं दिम्भ इति जातम्। इतः परं किं भवति इतः परं दम्भ इत्यत्र हलं ताच्च इति सूत्रेण सनः कित्वं भवति। किं भवति सन् प्रत्ययस्य कित्वरूपधर्मस्य अतिदेशः भवति। सन् मध्ये कित्वं नास्ति ककारः इति यस्य सः कित् भवति सनि कित्वं नास्ति सत्यं वा सन् कित् अस्ति वा सन् मध्ये स न द्वयमेव अस्ति तत्र ककारः नास्ति तस्मात् सन् कित् नासीत् परन्तु अतिदेशः क्रियते केन सूत्रेण हलन्ताच्च इति सूत्रेण। हलन्ताच्च किं वदति सूत्रम् इक्समीपात् हलः परः झलादिः सन् कित् स्यात् इति वदति। किं वदति इक् समीपात् हलः परः झलादिः सन् कित् स्यात्। एकदा एवं लिखित्वा पश्यन्तु दि म भ सन् एवं वर्तते। इदानीं किं वर्तते दि म भ स इति वर्तते सन् पुरतः अस्ति। सन् अयं झलादिः अस्ति वा
सत्यं सकारः अस्ति इत्युक्ते सनि आदिमः वर्णः सकारः, तर्हि झलादिः अस्ति, इष्टं सिद्धं, झलादिः सन् पुरतः अस्ति। पूर्वं किमपेक्षितं, कस्मात् परः झलादिः सन् भवेत्, हलन्तात् परः। हल् अस्ति वा अन्तिमः वर्णः, दम्भधातु भकारः अस्ति, तस्मात् हलः परः जलादिः सन्, सत्यं। तर्हि हल् कीदृशः भवेत् इत्युक्ते हल् इक् समीपः भवेत्। इक् इत्युक्ते इ उर् ल् वर्णचतुष्टयं, वर्णचतुष्टयम् इक्। तर्हि इक् समीपात् हलः परः सन् कित् भवति इति वक्तव्यम्। इदानीं पश्यन्तु, इक् वर्णः कुत्र अस्ति, दि इत्यत्र इकारः इक् वर्णः, तस्य समीपे वर्तमानः हल् वर्णः कः, मकारः, सत्यं वा? सम्यक् पश्यन्तु कथमस्ति, दि म भ स इति वर्तते, इक् कः, इकारः, तस्य समीपवर्ति हल् कः, मकारः। मकारस्य अग्रे झल् अस्ति वा, झलादिः सन् अस्ति वा, न वर्तते, मध्ये भकारः वर्तते, सत्यं वा? मकारस्य अग्रे झलादिः सन् नास्ति, मकारस्य अग्रे भकारः अस्ति, भकारस्य अग्रे अस्ति सन्। सम्यक्तया दृश्यताम्। आदौ द वर्स्ति, ततः परम् इकारः, ततः परं मकारः, भकारः, ततः परं सन् अस्ति। अपेक्षा कुत्र अस्ति, हलन्ताच्च इति सूत्रस्य प्रवृत्त्यर्थं किम् अपेक्षितम्, इक् वर्णः अपेक्षितः, तस्य अग्रे हल् वर्णः अपेक्षितः, तस्य अग्रे झलादिः सन् अपेक्षितः। परन्तु अत्र एवमस्ति, इक् वर्णः अस्ति, दि इत्यत्र इकारः, तस्य अग्रे हल् वर्णः अस्ति, मकारः, तस्य अग्रे झलादिः सन् अस्ति वा, नास्ति, तस्य अग्रे अस्ति भकारः, ततोपि अग्रे अस्ति झलादिः सन्। तर्हि कथम् अत्र सन् प्रत्ययस्य कित्वम् उच्यते इति प्रश्नः। कथमत्र सन् प्रत्ययस्य कित्वम् उच्यते, वक्तुं न शक्यते खलु इति प्रश्नः। किमर्थं न शक्यते, भोः इक् समीपः यः हल् मकारः, तस्य अग्रे सन् नास्ति, तस्य अग्रे भकारः अस्ति, ततोपि अग्रे सन् अस्ति। यतो हि भवता सूत्रं किमुच्यते, हलन्ताच्च इत्युच्यते। हल् इति एकः हल् वर्णः इति अर्थं स्वीकुर्मश्चेत् अत्र हल् वर्णद्वयमस्ति, एकः हल् वर्णः नास्ति, हल् वर्णद्वयमस्ति, तर्हि अत्र सनः कित्वं न शक्येत इति दोषः। अतः किं कुर्मः, वर्णग्रहणे जातिग्रहणम् इति स्वीकुर्मः। हल् इत्युक्ते हल्त्वजातिमान् इत्यर्थः। एकः हल् इति नार्थः, हल् इत्युक्ते हल्त्वजातिमान् इत्यर्थः। हल्त्वजातिः मकारेपि अस्ति, भकारेपि अस्ति, अस्ति वा न वा? तर्हि इदानीं किं जातम्, इकः अनन्तरं, दि इति इकः अनन्तरं भवन्तः 5-6 हल् वर्णान् स्थापयन्ति चेदपि इक् समीपात् हलः परः एव सम्भवति। मध्ये कियन्तः वा हलः भवन्तु, इक् समीपात् हलः परः एव सम्भवति। यदि न स्यादेवं जातिग्रहणं न क्रियेत, तदानीं कः अर्थः स्यात्, एकः एव हल् भवेत् इत्यर्थः स्यात्। तदानीं दिप्सति इति रूपं न सिद्ध्येत् इति दोषः। दिप्सति इति रूपसिद्धिम् एकदा वक्ष्यामि। दम्भधातोः सन्प्रत्यये दकारस्य इकारकरणानन्तरं दिमभु स इति वर्तते। दिमभु स इत्यवस्थायां हलन्ताच्च इति सूत्रेण सकारस्य कित्वं, कित्वं यदा भवति तदानीं मकारस्य लोपः भवति। अनिदितामलोपधायाः अस्तु, मकारस्य लोपः भवति। मकारस्य लोपः भवति चेत् किं रूपं जातं, दिभु सति इति जातं, दिभु सति इति जातम्। इदानीं किं भवति, एकाचो भषो भष् झषन्तस्य ध्वोः इति किञ्चित् सूत्रमस्ति। तत् किं करोति, दकारस्य महाप्राणधकारं करोति, धि इति जातं। धि इति पूर्वमासीत्, इदानीं धि इति रूपं जातं। धि इत्यनन्तरं भकारस्य झलां झष् झषि इति सूत्रेण अल्पप्राणबकारः जष्ट्वं भवति। एतत् सूत्रम् इकोणचि इत्यस्य अग्रे एव लघुसिद्धान्तकौमुद्यामस्ति। तर्हि जलां जष् झषि इत्यनेन जष्ट्वं भवति बकारः, तर्हि दिभु सति इति वर्तते।
इदानीं बकारस्य किं भवति खरि च इत्यनेन चर्त्वं भवति। एतत् सूत्रमपि लघुकौमुद्यामस्ति। खरिपरे झलाञ्चरः स्युः इति वदति। खर् वर्तते सकारः, तस्मिन् परतः झल् वर्णस्य बकारस्य चकारे अर्चर्त्वेन पकारे धिप्सति इति रूपम्। अत्र मध्ये यः पूर्वं दिमु भू इत्यत्र मकारः आसीत् तस्य लोपं कर्तुं सनिक्कित्वम् अपेक्षितम्। तस्य मकारस्य लोपार्थं सन् प्रत्ययस्य कित्वम् अपेक्षितम्। तत् कित्वं कथमागच्छति? वर्णग्रहणे जातिग्रहणम् इति ज्ञापनेन एव आयाति। इतरथा दिप्सति इति रूपमेव न स्यात्। अतः एकग्रहणस्य किं प्रयोजनम्? एकग्रहणं व्यर्थं स ज्ञापयति। किं ज्ञापयति? अन्यत्र वर्णग्रहणे जातिग्रहणं भवति इति। अवगतं वा? इति एतावता किम् उक्तम्? एकग्रहणस्य प्रयोजनम् उक्तम्। इदानीं पुनः प्रश्नः, अनाङ् इति किमर्थम्? सूत्रे अनाङ् इति मास्तु इति पुनः प्रश्नः पृष्टः। किं सूत्रं भवतु? निपातः एकाच् इति सूत्रं भवति। अयि भो, आङ् इत्यपि एकाच् वर्तते, तत्र वारणं कथं कर्तुं शक्यते? आङ् इत्यत्र दोषः खलु भवति इति प्रश्ने तत्र प्रश्नः कुत्र? मया ह्यः एव एतदुक्तं। ङिति अङिति च कोऽपि भेदः न ज्ञायते। कः ङित् कः अङित् इति न ज्ञायते लोके तु। व्यवहारकाले आ इत्येव प्रयुज्यते। सा ङित् अस्ति वा नास्ति वा इति न ज्ञायते। भवान् अनाङ् इति करोति चेदपि कदा प्ररक्ष्यसंज्ञा भवति कदा न भवति इति अहम् अवगन्तुं न शक्नोमि। तस्मात् आ उदकान्तादित्यत्र ओदकान्तादिति भवति, अन्यत्र न भवति। आ एवन्नु मन्यसे इत्यत्र न भवति इति कथं ज्ञायते मया? उभयत्रापि वर्तते आ एव। तर्हि भवता अनाङ् इति उच्यते चेदपि मया अवगन्तुं न शक्यते कुत्र प्रत्ययसंज्ञा कर्तव्या कुत्र न कर्तव्या इति। अतः अनाङ् इति न करोतु इति पुनः पृच्छति। अनाङ् इति किमर्थम्? आ उदकान्तादोदकान्तात् अत्र प्रकृतिभावः न भवति, प्रत्ययसंज्ञा न भवति। परन्तु इह कस्मान्न भवति? आ एवन्नु मन्यसे, अत्र भवति प्रकृतिभावः, प्रकृतिसंज्ञा भवति। अयमाकारः आङ् नास्ति, पूर्वमुक्तः आकारः आङ्, कथं भवता एवं भेदः उच्यते इति प्रश्ने तत्र वदति सानुबन्धकस्य इदम् आकारस्य ग्रहणम् अननुबन्धकश्च अत्र आकारः। भोः, आ उदकान्तात् ओदकान्तादित्यत्र आकारः अननुबन्धकः, तत्र ङित्वं नास्ति। आ एवन्नु क्षम्यताम् आ उदकान्ताद् ओदकान्तादित्यत्र आकारः ङित्, ततः तत्र किन्न भवति? प्ररक्ष्यसंज्ञा न भवति, अतः गुणः भवति ओदकान्तात्। आ एवन्नु मन्यसे इत्यत्र आकारः ङित् नास्ति, अतः तत्र प्ररक्ष्यसंज्ञा भवति, अतः आ एवन्नु मन्यसे इति प्रकृतिभावः इति यदि भवान् वदति, पुनः प्रश्नः, क्व पुनरयं सानुबन्धकः क्व पुनरयं निरनुबन्धकः इति कथं ज्ञातव्यं भोः? अवगन्तुमेव न शक्यते कदा अस्य अनुबन्धः आसीत् कदा नासीदिति। इति प्रश्ने अस्माभिः ह्यः एषा कारिका पठिता। ईषदर्थे किया योगे मर्यादाभिविधौ च यः एतमातं ङितं विद्यात् वाक्यस्मरणयोरङित् इति विवेकः इति वदति। एतत् पश्यतु भवान्, ईषदर्थे क्रियायोगे मर्यादायाम् अभिविधौ च यदि आकारः प्रयुज्यते तर्हि सः ङित् अस्ति इति स्वीकरोतु, तत्र सन्धिं करोतु। यदि वाक्ये स्मरणे च सः आकारः प्रयुज्यते तर्हि तत्र ङित् नास्ति इत्यर्थः, तत्र प्रकृतिभावः भवता कर्तव्यः इति एतावता एतत् सूत्रं समाप्यते। निपात एका जना। अत्र कैयटेन अस्माभिः ह्यः यः अंशः तत्र पठितः, सिद्धान्तकौमुद्याः स्मरणकाले यः यः अंशः तत्र पठितः इत्युक्ते ईषदर्थे क्रियायोगे मर्यादायाम् अभिविधौ वाक्ये स्मरणे च षड् उदाहरणानि यानि अस्माभिः ह्यः दृष्टानि तेषां विषये एव विवरणमस्ति, तद्भवन्तः अग्रे पठितुमर्हन्ति इति एतावता निपात एका जना इति सूत्रं समाप्तम्। इत ऊर्ध्वं वर्तते ओत् इति सूत्रं। तत्सूत्रम् अत्यन्तं किं लघुभूतं, अतिदीर्घं नास्ति, परन्तु केचन संशयाः सर्वे आगच्छन्ति, अत्र विचाराः
विशिष्टाः आयान्ति तद्वयम् अग्रिमे अवधौ पश्यामः। योगेन चित्तस्य पदेन वाचां बलं शरीरस्य च वैद्यकेन योपाकरोत्तम्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि।